देहि सौभाग्यमारोग्यं देहि मे परमं सुखं रूपं देहि जयं देहि यशो देहि दुसो जहि ऐ भो अस्मिन् आमुखपटले अस्मिन् गणे पठनाय संलग्नाः संयुक्ताः छात्राः यथा भवन्तः जानन्ति यदिदानीं वैयाकरणसिद्धान्तकौमुद्याः कारकप्रकरणं चलति। तस्मिन् कारकप्रकरणे षष्ठी विभक्तेः कः अर्थः इत्यस्य निर्धारणं यत्र वर्तते तद् प्रकरणं चलति, अर्थात् षष्ठी प्रकरणं। तस्मिन् षष्ठी प्रकरणे यद् सूत्रमस्ति आशिषिनाथः आशिषिनाथः इति सूत्रादारभ्य एव अद्य पाठः भविष्यति। अतः अहं साक्षात् स्वकीयं विषयम् उपस्थापयामि। आशिषिनाथः इत्यस्मिन् सूत्रे पदद्वयं विद्यते। एकं पदमस्ति आशिष इति सप्तम्याः एकवचनं, द्वितीयं च पदमस्ति नाथः इति प्रथमायाः एकवचनं। तत्र नाथ्रिधातोः अर्थचतुष्टये शक्तिः यांच उपताप ऐश्वर्य आसीः इत्यादिषु अर्थेषु नाथ धातोः शक्तिः वर्तते। नाथ धातु पद नाथ धातु उपस्थाप्यः यः अर्थः नाथ धातुना उपस्थाप्यः यः अर्थः सः अर्थः अस्ति यांच अर्थः, उपताप अर्थः, ऐश्वर्य अर्थः अथ च आसीः अर्थः। एतदर्थवाचकात् नाथ धातोः नाथ्रि इति धातोः यदा घञ् प्रत्ययः क्रियते संज्ञायां तदा नाथः इति भवति। आशिष इत्यत्र आंग उपसर्गक सासु अनुशिष्टौ इत्यस्मात् धातोः यदा इ प्रत्ययः भवति अथ च सासः इत् इत्यनेन सूत्रेण धातोरुपधाभूतस्य अकारस्य स्थाने इत्त्वं कृते सति मूर्धन्यादेशे च कृते सति आशिष इति भवति। सप्तम्याः एकवचने आशिष इति। आशिष इत्यस्मिन् पदे या सप्तमी सा तस्याः सप्तम्याः विषयत्वमर्थः। अतः निष्कर्षेण अस्य सूत्रस्य अर्थः एवं वक्तुं शक्यते यद् यांच उपताप ऐश्वर्य आसीः एतेषु अर्थचतुष्टयेषु मध्ये यदा आशीर्वादात्मकः नाथ धातुः विद्यते, आशीर्वादात्मकः यदा अर्थः विवक्षितः तदा नाथ धात्वर्थ क्रियानिरूपितं यद् कर्मत्वं तस्य कर्मणः शेषत्वेन विवक्षायां षष्ठी विभक्ति भवति। यथा उदाहरणं दत्तं दीक्षितेन सर्पिषो नाथनमिति। तत्र अर्थः उक्तः आसीः अर्थस्य नाथतेः शेषे कर्मणि। उदाहरणं दत्तं यद् सर्पिषो नाथनम्। अत्र सर्पिषो नाथनम् इत्यनेन वाक्येन कः बोधः भवति? अस्य वाक्यस्य प्रयोगः किम् अभिप्रेत्य कृतं वर्तते? तदा यदा विचारयामि तदा मम मनसि अयमेव विचारः आगच्छति यद् कस्यचित् जनस्य पार्श्वे सर्वमस्ति किन्तु घृतं नास्ति। सः याञ्चां करोति, सः भगवन्तं प्रार्थयति यद् मदपार्श्वे घृतमपि स्यात्। अतः तस्य जनस्य प्रार्थनां श्रुत्वा भगवन्तः आशीर्वादं ददति। अतः अत्र नाथ धातुः
आशीर्वादात्मकः आशीर्वादार्थात्मकः। तो आशीर्वाद रूपार्थ वाचकः यह नाथ धातुः तस्य धातोः क्रिया निरूपितं कर्मत्वं सर्पिस अर्थ विशिष्टे सर्पिस पदार्थे विद्यते। अतः सर्पि शब्दस्य कर्म संज्ञा प्राप्ता, किंतु प्राप्तायाः कर्म संज्ञायाः अपि यदा शेषत्वेन विवक्षा क्रियते तदा षष्ठी विभक्ति भवति आशिषो सर्पिषो नाथनम्। अर्थचतुष्टयेषु यदा आशीर्वादात्मकः अर्थः नैव विवक्षितः नाथ धातोः तदा षष्ठी विभक्तिः न भवति। यथा मया उक्तं यद् नाथ धातोः चत्वारः अर्थाः सन्ति यांचा उपतापः ऐश्वर्य अथ च आसीः। तो यदा अर्थचतुष्टयेषु मध्ये आसीः अर्थात आशीर्वादात्मकः अर्थः नास्ति तदानीन्तन काले नाथ धात्वर्थ क्रिया निरूपितं यद कर्मत्वं तस्य कर्मणः शेषत्वेन विवक्षायां षष्ठी विभक्तिः नैव भवति इति मत्वा पृच्छति आसीसीति किम्। तो माणवकं नाथनम्। माणवकं नाथनम् इत्यत्र नाथ धातोः इत्यस्मिन् वाक्ये नाथनम् इत्यत्र यः नाथ धातुः सः आशीर्वादरूपार्थबोधकः नास्ति, आशीर्वादरूपार्थवाचकः नास्ति, किंतु यांचारूपार्थवाचकः। अतः यांचारूपार्थवाचकः यदा नाथ धातोः उपादानं क्रियते वाक्ये तदा तद्घटित नाथ धात्वर्थ क्रिया निरूपितं यद कर्मत्वं भवति तस्य कर्मणः शेषत्वेन विवक्षायां षष्ठी विभक्तिः न भवति, किंतु कर्म संज्ञैव भवति। अतः माणवकं नाथनम् इत्यत्र न षष्ठी विभक्तिः किंतु द्वितीया विभक्तिः सर्पिषो नाथनम्। माणवकं नाथनम् सर्पिषो नाथनम् इति वाक्यस्य कः अर्थः? तो अर्थं कथयति यत् तत्संबंधनी यांचा। तत्संबंधनी अर्थात सर्पिष नहीं तत्संबंधिनी यांचा अर्थात माणवक संबंधिनी यांचा न तो आशीर्वादः रूपः अर्थ विवक्षितः। द्वितीयं सूत्रमस्ति जासि निग्रहण नाट क्राथ पिशाम हिंसायाम। अस्मिन् सूत्रेपि पदद्वयं हिंसायाम इति सप्तम्यर्थः हिंसायाम इति सप्तम्याः एकवचनम् अथ च जासि निग्रहण नाट क्राथ पिशाम इति षष्ठ्याः बहुवचनं रूपम्। तो हिंसायाम इत्यत्र या सप्तमी तस्याः सप्तम्याः अपि विषयत्वमेव अर्थः अर्थात हिंसा विषये। तो तत्र जासि निग्रहण नाटक्राथ पिशाम इत्यत्र इत्यस्मिन् पदे समस्यन्ते समासभूते पदे यावन् घटकीभूतानि यानि पदानि सन्ति तानि सर्वाणि धातुबोधकाः एव सन्ति। जासि इति धातुबोधकं पदं, निप्रहण इति निप्रापूर्वक हन धातुबोधकम्, एवमेव नाट इति धातुः वर्तते, एवमेव क्राथ इति धातुः वर्तते, एवमेव पिश इति धातुः वर्तते। एतेषां धातूनां यद् एतेषां धातूनां समभिव्यहारे एतद् धातु निष्पन्न क्रियावाचक पद घटितं यद् वाक्यं तस्मिन् वाक्ये एतद् अन्यतर धात्वर्थ क्रिया निरूपितं यद् कर्मत्वं तस्य कर्मणः शेषत्वेन विवक्षायां षष्ठी विभक्तिः भवति इति सूत्रस्य सामान्यः अर्थः। अत्र जासि धातुः अत्र सूत्रे यद् पठितं जासीति निग्रहणीति तर्हि जस् मूलतः धातुः विद्यते मूलभूतः धातुः विद्यते जस् इति। जस् धातुः गणत्रये पठितं
अथवा गणद्वये पठितं जसु मोक्षणे विद्यते अथ च जसु हिंसायां विद्यते अथ च जस ताडने विद्यते इति जस धातोः अर्थत्रये पाठः गणपाठे जस धातोः अर्थत्रयः निर्धारितः जसु मोक्षणे अर्थात मोक्षणार्थकः विद्यते जस धातुः जसु हिंसायां हिंसार्थकः विद्यते जस धातुः अथ च जसु ताडने ताडनार्थकः विद्यते जस धातुः तत्र ताडनार्थकः यः जस धातुः अथ च हिंसार्थकः यः जस धातुः सः जस धातुः चुरादिगणे पठितः मोक्षणार्थकः यः जस धातुः सः दिवादिगणे पठितः किन्तु अत्र दिवादिगण पठितस्य जस धातोः ग्रहणं भवति अथवा चुरादिगण पठितस्य जस धातोः ग्रहणं भवति इति विचारणायां सूत्रे जास् इति पदम् उक्तं तो जास् इति पद निर्देशेन इदं ज्ञायते यत् चुरादिगण पठितस्यैव धातोः जस धातोः ग्रहणं भवति यतोहि यदा जस इत्यस्मात् धातोः णिच् प्रत्ययः भविष्यति तदा उपधायाः वृद्धौ सत्यां जास् इति निर्देशः भवितुमर्हति दिवादिगण पठितः यः धातुः तस्मात् धातोः णिच् प्रत्ययः न भवितुमर्हति स्वार्थे किन्तु दिवादिगण पठितत्वेन दिवादिभ्यः स्यन् इत्यनेन सूत्रेण स्यन् विकरणं भवितुमर्हति किन्तु अत्र स्यन् विकरणस्य निर्देशः न कृतः जास् इति निर्देशः कृतः अतः जास् इति निर्देशेन इदं ज्ञायते यदत्र मोक्ष ताडनार्थकः अथ च हिंसार्थकः यः दिवादिगणे यः चुरादिगणे पठितः धातुः जस धातुः तस्यैव धातोः ग्रहणं भवति एवमेव द्वितीय वर्तते निप्रहण इति निप्रापूर्वक हन धातुः भवन्तः जानन्ति हन हिंसा गत्योः तो हिंसार्थकः गत्यर्थकश्च यः हन धातुः सः हन धातुः अदादिगणे पठितः हन धातोः अर्थः प्राणवियोगानुकूल व्यापारः किन्तु यत्र निपूर्वक प्रापूर्वक हन धातुः विद्यते तद हन धात्वर्थ क्रिया निरूपितं यद कर्मत्वं तस्य कर्मणः शेषत्वेन विवक्षायां षष्ठी विभक्तिः निप्रहण इति एवमेव नट धातुः विद्यते धातुः हिंसार्थकः नट धातुः हिंसार्थकः विद्यते एवमेव क्रथ धातुः हिंसार्थकः विद्यते क्रथ धातुः क्राथ इति विचारयन्तु पश्यन्तु सूत्रे क्राथ इति निर्दिष्टं सूत्रे नाथ इति निर्दिष्टं नाथ इति निर्देशस्य सिद्धि तावद् न भवितुमर्हति यावद् नथ धातोः णिच् प्रत्ययः न क्रियते णिच् प्रत्यये कृते सत्येव उपधायाः उपधायाः स्थाने वृद्धिर्भविष्यति अतः नथ धातुः अपि हिंसार्थकः यः नथ धातुः तस्य धातोः अपि चुरादिगण पठितस्यैव ग्रहणं भवति एवमेव क्रथ यः धातुः विद्यते तस्यापि चुरादिगण पठितस्यैव ग्रहणं भवति अन्यथा क्राथ इति निर्देशस्य असंगत्यापत्तिः एवमेव पिस पेष्टने पिस धातुः विद्यते पिस धातुः अपि हिंसार्थकः अतः पिस धात्वर्थ क्रिया निरूपितं यत् कर्मत्वं भवति तस्य कर्मणः शेषत्वेन विवक्षायां षष्ठी विभक्तिः अत्र विचारयन्तु यदस्मिन् सूत्रे हिंसायाम् इति कथितं तो ये धातवः अस्मिन् सूत्रे पठिताः ये धातवः ते धातवः यदि हिंसार्थकाः भविष्यन्ति अर्थात तेषां धातूनाम् अर्थः यदा हिंसार्थकः भविष्यति हिंसार्थकत्वे विद्यमानानां
धातूनाम् एव ग्रहणं भविष्यति, न तु तद् बहिर्भूतार्थानां हिंसायामिति निर्देशात्। हिंसार्थकः यः धातुः विद्यते तस्य धातोः पाठः चुरादिगणे एव। एवं रीत्या हिंसायामिति कथने नैव अस्य निर्णयः भविष्यति। अयं निर्णयः भवितुं शक्नोति यद् चुरादिगण पठितस्यैव जस् धातोः ग्रहणं भविष्यति, न दिवादिगण पठितस्य। एवमेव समेषां धातूनां हिंसार्थकत्वेन तद् भिन्नार्थकानां व्यावृत्तिर्भविष्यत्येव। पुनः जासि क्राथ नाट इति निर्देशः किमर्थं निर्देशः कृतः इति विचारणायां केचन आचार्याः उक्तवन्तः यद् जासि इति निर्देशेन इदं ज्ञाप्यते यद् यदा णिच् प्रत्ययस्य श्रवणं भविष्यति तदा एव तद्धात्वर्थ क्रियानिरूपित कर्मत्वस्य शेषत्वेन विवक्षायां षष्ठी विभक्ति। यदि णिच् प्रत्ययस्य श्रवणं न भविष्यति चेत् तदा जस् धात्वर्थ क्रियानिरूपितं यद् कर्मत्वं तस्य कर्मणः तस्य कर्मत्वस्य शेषत्वेन विवक्षायां षष्ठी विभक्ति न भविष्यति। णिच् प्रत्ययस्य श्रवणं कुत्र भवति? णिच् प्रत्ययस्य श्रवणं लट् लकारे भवति, लुङ् लकारे अथ च लङ् लकारे णिच् प्रत्ययस्य श्रवणं न भवति। अतः यदा जस् धातुना निष्पन्नं यद् क्रियावाचकं लङ् लकारस्य रूपं भविष्यति अथ च लुङ् लकारस्य रूपं भविष्यति तदा जस् धात्वर्थ क्रिया निरूपितस्य कर्मत्वस्य कर्मण अशेषत्वेन विवक्षायां षष्ठी विभक्ति न भविष्यति इति ज्ञापयितुम् एव जासि इति निर्देशः कृतः। एवञ्च नट धातोः लुङ् लकारे रूपं भवति नट अनिनटति रूपं भवति। क्राथ धातोः कृथ धातोः अक्रथत् इति इत्यादि रूपं भवति। तो अनिनटत् यदि अनिनटत् इति पदं विद्यते चेद् वाक्ये तदा तद्धात्वर्थ क्रियानिरूपितस्य कर्मणः शेषत्वेन विवक्षायां षष्ठी विभक्तिः नैव भवति इति निर्धारयितुम् इति ज्ञापयितुमेव सूत्रे जास् इत्यादि निर्देशः कृतः वर्तते। इदानीम् उदाहरणं कथयामि यद् तदेव उक्तं यत् हिंसार्थानाम् येषां शेषे कर्मणि षष्ठी स्यात्। येषां सूत्रपठितानां धातूनां हिंसार्थानां हिंसारूपार्थबोधकानां धातूनां समभिव्यहारे शेषे कर्मणि अर्थात कर्मणः शेषत्वेन विवक्षायां षष्ठी विभक्तिः भवति। पूर्वं सर्वप्रथमं जास् इत्यस्य उदाहरणं प्रदीयते चौरस्य उज्जासनं। चौरस्य उज्जासनम् उत उपसर्गक अत्र हिंसार्थक जस् धातुः विद्यते। णिच् प्रत्ययः जास् इति भवति। ततश्च लिट् प्रत्यये कृते सति जासनम् इति भवति। तत्र जासनम् इत्यत्र लिट् प्रत्यय प्रकृतिभूतः यः धातुः जस् धातुः तद्धात्वर्थ क्रियानिरूपितं कर्मत्वं विद्यते चौरुपदे। अतः चौरुपदात् द्वितीया भवितुमर्हति, किन्तु कर्मत्वस्य यदा शेषत्वेन विवक्षा क्रियते तदा षष्ठी विभक्तिः चौरस्य उज्जासनम्। अग्रे कथयति यद् सूत्रे निप्रहणम् इत्युक्तं। निप्रहणम् इत्यत्र हन धातुः विद्यते यथा मया पूर्वमुक्तं नीत्युपसर्गः प्राइत्युपसर्गः। किन्तु एवं नास्ति यद् निप्रा इत्युभय उपसर्ग विशिष्टः हन धातु समभिव्यहारे एव कर्मणः शेषत्वेन विवक्षायां षष्ठी। किन्तु यदि
मात्र प्रपूर्वकः अपि हन धातुः विद्यते अथवा मात्र निपूर्वकः अपि हन धातुः विद्यते तदा अपि तद्धात्वर्थक्रिया निरूपित कर्मत्वस्य शेषत्वेन विवक्षायां षष्ठी विभक्तिः भवितुम् अर्हति। तदेव उक्तं तदेव कथयति निप्रौ संघतौ विपर्ययस्तौ व्यस्तौ वा। निप्रौ संघतौ, संघतिः समुदायः अर्थात निप्र इत्युभयोः उपसर्गयोः यदा समुदायः भवति अर्थात नि इति उपसर्गस्यापि प्रयोगः प्रा इति उपसर्गस्यापि प्रयोगः तदानीन्तन कालेपि हन धात्वर्थक्रिया निरूपितं कर्मत्वं भविष्यति। एवमेव विपर्ययस्तौ व्यस्तौ वा लिखितं। विपर्ययौ, विपर्ययः अर्थात मात्र नि उपसर्गः विद्यते अथवा मात्र प्रा इत्युपसर्गः विद्यते तदानीन्तन कालेपि प्रहन, प्रहन इति क्रिया निरूपितं यत् कर्मत्वं भविष्यति कर्मत्वं भवति तस्य कर्मणः शेषत्वेन विवक्षायामपि षष्ठी विभक्तिः साधुरेव। विपर्ययस्तौ व्यस्तौ वा। उदाहरणमपि तथा भूतमेव दत्तं चौरस्य निप्रहणनं, निप्रहणनं। तो निप्र इत्येतद् उपसर्ग विशिष्ट, निप्र इत्येतद् उपसर्ग द्वय विशिष्ट हन धातोः लिट् प्रत्यय कृते सति हननमिति भवति। निप्र इत्युपसर्गः अतः निप्रहणनं। निप्र अत्र समुदायस्य उदाहरणं दत्तम्। अस्यां क्रियायां नि अपि वर्तते, नि इत्युपसर्गः अपि वर्तते, प्रा इत्युपसर्गः अपि वर्तते अतः निप्रहणं। हन धातोः प्राणवियोगानुकूलो व्यापारः। तो प्राण वियोग रूप फलस्य आश्रयः विद्यते चौर इति। अतः प्राण वियोग रूप फलाश्रयत्वेन हन धात्वर्थः यः व्यापारः तद् व्यापारजन्यं यद् फलं प्राण वियोग रूपात्मकं फलं तस्य फलस्य आश्रयः विद्यते चौर इति। अतः तत्र कर्मत्वं प्राप्तं। तस्य कर्मत्वस्य शेषत्वेन विवक्षायां षष्ठी विभक्तिः तो चौरस्य निप्रहणनम्। एवमेव व्यस्तौ अपि प्रणिहननं। तो प्रणिहननम् इत्यत्र मात्र प्राधातुः मात्र प्राणि, प्राणि इत्युपसर्गः अर्थात पूर्वं किमासीत्, पूर्वं चौरस निप्रहणं नि इत्युपसर्गः पूर्वमासीत्, प्रा इत्युपसर्गः अनन्तरम् आसीत्। इदानीं प्रा इत्युपसर्गः पूर्वः विद्यते, पूर्वं विद्यते, नि इत्युपसर्गः अनन्तरं विद्यते। तदेव उक्तं विपर्ययौ अर्थात उपसर्गयोः विपर्ययः भवति। एवं नावश्यकं यद् नि प्रा इत्येव भवितव्यं।